श्री गणेशाय नमः। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शिवरुदि स्मेराननाम्भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रीकपालोत्पले खड्गं चादधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धीश्वरी गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धनेन कृपया सिञ्चत्वमस्मादृशं खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रत्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमल मुण्डद्वयीमूर्धज ग्रन्थिश्रेणिनृमुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना बिन्द्वर्धचन्द्राम्बिके हुं फट्कारमयी त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननी त्रिधाम घटिता स्थूलातिसूक्ष्मा परा वेदानां न हि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वर त्रिनयन ब्रह्मादिसाम्यात्मनः संसाराम्बुधिमज्जने पटुतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवाजय सङ्गरे विजयिनो निश्शङ्कमङ्के गताः देवोऽहं भुवनेन मे समैति स्पर्धां वहन्तः परे तत्तुल्यां नियतं यथा शशिरवि नाशं व्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरा द्रष्टुं च शक्तान् ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो दाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखः सिद्धास्तथा वैरिणाम् स्तम्भश्चापि वराङ्गने गजघटा स्तम्भस्तथा मोहनम् मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षूद्रोऽपि वाचस्पतिः। फलश्रुतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद् भवेत्
लक्ष्मीमनश्चरां प्राप्य भुक्त्वा भोगान्यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमाप्नुयात् इति श्रीबृहन्नीलतन्त्रे तारास्तोत्रं सम्पूर्णम्।